इट बिगिन विथ द प्रार्थना गुरुरेव गतिर्गुरुमेव भजे गुरुणेव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरो मम पाहि गुरो, गुरो मातामह मा महाशैलम् महस्तदपितामहम् मा कारण जगता नक्षत्रोत्र बोध पैनलने आशाशय श्रीमत्केत भोगीन्द्र भोगमणिराजितपुण्यमूर्ते योगीशशाश्वतशरण्य भवाभिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम् ब्रह्मेन्द्र रुद्रमरुदर्क किरीटकोटिसङ्घट् घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् दग्धतनुरस्य त्वत्पादपद्मसरसिं शरणागतस्य लक्ष्मी मम देहि करावलम्बम् संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य रोत्कम्पितप्रचुरतालुकमस्तकस्य प्रचुरतालुकमस्तकस्य लक्ष्मीन्द्रसिंहेहि करावलम्बम् संसारपूपमतिघोरमगाधमूलम् सम्प्राप्य दीनस्य देव कृपया पदमागतस्य लक्ष्मीवृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघातनिष्पीड्यमानवपुषः सकलार्तिनाशा

विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारवृक्षमघबीजमनन्तकर्मशाखायुतं कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनम् पततो दयालो लक्ष्मी नृसिंह मम करावलम्बम् संसारसागर विशाल विग्रहस्य व्यग्रस्य रागनि पीडितस्य लक्ष्मी मम देहि करावलम्बम् संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे माम् प्रह्लादखेदपरिहारकृतावतार लक्ष्मी मम देहि करावलम्बम् संसार घोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरार्जितस्य आर्तस्य निदाग सुदुःखितस्य लक्ष्मी मम देहि करावलम्बम् बध्वागले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरे नृसिंह मम देहि करावलम्बम् अन्धस्य मे कृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रिय धेयैः मोहान्धकारपुहरे विनिपातितस्य लक्ष्मी मम देहि करावलम्बम् प्रह्लादनारद पराशरपुण्डरीकव्यासादिभागवत पुङ्गहृन्निवास भक्तानुरक्तपरिपालन पारिजात लक्ष्मीन्द्रसिंह मम देहि करावलम्बम् लक्ष्मीन्द्रसिंहचरणाब्ज स्तोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पद सरोजमखण्डरूपम् यान्ति तत्पद सरोजमखण्डरूपं

नमः शिवाय कामनेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालत नमः शिवाय शूलभिन्नदुष्टदक्ष पालत नमः शिवाय

नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्र हेतवे नमः शिवाय आपदद्रिभेद आपदद्रिभेद आदत्रिभेद टंक नमः नम शिवा नमः शिवाय नम नमः शिवाय हस्त नम नमः नम शिवाय आपद त्रिभेद नम शिवाय आपद त्रिभेद शिवाय पापहारी पापहारी पापहारि दिव्य सिंधु दिव्य सिंधु दिव्य सिंधु मस्तते नमः शिवाय मस्तते नमः शिवाय मस्त नमः शिवाय पापहारि दिव्यसिन्धु मस्तते नमः शिवाय पापहारि दिव्यसिन्धु मस्तते नमः शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे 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 लसन्नमस्तते नमः शिवाय लसन्नमस्तते नमः शिवाय

शपदोष खंडन प्रशस्त ते नम शिवाय शपदोष खंडन प्रशस्त ते नम शिवाय आपद त्रिभे दटंक शिवाय आपद्रिभेद हस्त नम शिवाय द्रिभेद नमः शिवाय पाप हिदिव्य सिंधु मस्त नमः शिवाय पाप हिदिव्य सिंधु मस्त नमः शिवाय पाप हिदिव्य सिंधु मस्त नमः शिवाय पापधारिणी लसन् नमस्तते नमः शिवाय पापदारिणे लसन् नमस्तते नमः शिवाय पापदारिणे लसन् नमस्तते नमः शिवाय शापदोष नमः शिवाय शोष खंडन प्रशस्त ते नम शिवाय शोष खंडन प्रशस्त ते नम शिवाय आपद्रिभेदंक हस्त नमः शिवाय पापहारिदिव्य सिंधुमस्तते नम शिवाय पा पापदारीणे लसन्नमस्तते नमः शिवाय खंडन प्रशस्तते नमः शिवाय पाप द्रिभेदस्तते नम शिवाय पापहारी दिव्य सिंधुमस्तते नमः शिवाय पापदारिणे लसन नमस्तते न पापदारिणे लसन्न मस्तते नमः पापदारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय आपदद्रिभेदटङ्क हस्तते शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेश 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 दिव्यभव्य भव्य दिव्य रूपते नमः शिवाय नमः शिवाय रूपते नमः शिवाय व्योम केश दिव्य भव्य व्योम केश दिव्य भव्य व्योमकेश दिव्य भव्य रूपते नमः शिवाय रूपते नमः शिवाय हे मेदिनी हे मेदिनी हे मेदिनी धरेन्द्र चापते नमः शिवाय धरेन्द्र चापते नमः शिवाय धरेन्द्र चापते नमः शिवाय हेम मेदिनी धरेन्द्र हे ममेदिनी धरेन्द्र हेममेदिनी धरेन्द्र चापते नमः शिवाय चापते नमः शिवाय चापते नमः शिवाय नाम मात्र नाम मात्र नाम मात्र दग्ध सर्व दग्ध सर्व दग्ध सर्व पापदे नमः शिवाय पापते नमः शिवाय पापते नमः शिवाय नाम मात्र द नाम नमः शिवाय सर्व नमः शिवाय सर्वपापते नमः शिवाय कामनैकथाय कामनैकतान कामनैकतान ऋद्दुरापदे नमः शिवाय कृपदे नमः शिवाय हृदुरा पदे नम शिवाय काम नहीं खान नम शिवाय काम नहीं कदान दुरापदे नम शिवाय काम नहीं खतान नम शिवाय व्योम भव्य रूपते नम शिवाय व्योम केश दिव्य रूपते नम शिवाय व्योम केश दिव्य रूपते नम शिवाय हेम मे धरेन्द्र चापते नम शिवाय धरेन्द्र चापते नमः शिवाय हेम मेदिनी धरेन्द्र चापते नमः शिवाय नाम मात्र दग्ध सर्वपापते नमः शिवाय नाम मातृदग्ध सर्वपापते नमः शिवाय नाम मात्र दग्धसर्वपापदे नमः शिवाय कामनैकता न हृद्दुरापदे नमः शिवाय कामनैकता न हृद्दुरापदे नमः शिवाय कामनैकता न हृद्दुरापदे नमः शिवाय ष दिव्य भव्य रूपते नम शिवाय हे दिनी दिने चापते नम शिवाय नाम, नाम पापते नम शिवाय कामनेकदाननदुरापते नम शिवाय व्योमकेश रूपते नमः शिवाय हेममेदिनीधरेन्द्र चापते नमः शिवाय नाम मात्र दग्ध सर्व पापते नमः शिवाय कामनैकतानहृद्दुरापते नमः शिवाय न्योमकेश दिव्य भव्य रूपते नम शिवाय हेम चाप चापते नम शिवाय मात्र ते नम शिवाय कौमकदानृदुरापते नम शिवाय ब्रह्म मस्तकावली ब्रह्ममस्तकावली ब्रह्ममस्तकावली निबद्धते नमः शिवाय निबद्धते नमः शिवाय निबद्धते नमः शिवाय ब्रह्ममस्तकावली निबद्धते नमः शिवाय ब्रह्म मस्तकावलीनि नमः शिवाय ब्रह्म मस्तकावलीनि नमः शिवाय जिंहगेन्द्र जिं हगेन्द्र जिंहगेन्द्र कुण्डलप्रसिद्धते नमः शिवाय कुण्डल प्रसिद्धते नमः शिवाय कुण्डलप्रसिद्धते नमः शिवाय जिंहगेन्द्रकुण्डल जिंहगेन्द्रकुण्डल जिं प्रसिद्धते नमः शिवाय प्रसिद्धते नमः शिवाय प्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीत ब्रह्मणे प्रणीता ब्रह्मणे प्रणीता वेद पद्धते नमः शिवाय प्रणीत वेद पद्धते नमः शिवाय प्रणीतवेद पद्धते नमः शिवाय जिम्हकाला जिम्हकाला जिह्ला देहदत्ता देहदत्त देहदत्त पद्धते नमः शिवाय पद्धते नमः शिवाय पद्धते नमः शिवाय जिंहकालदेहदत्ता जिंहकालदेहदत्ता जिह्कालदेहदत्त पद्धते नमः शिवाय पद्धते नमः शिवाय पद्धते नमः शिवाय ब्रह्म बद्धते नमः शिवाय ब्रह्ममस्तका बद्धते नमः शिवाय ब्रह्म नमः शिवाय बिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय जिं हगेन्द्रकुण्डल प्रसिद्धते नमः शिवायु लैन् सेकेण्ड् लैन् ओके जिं हगेन्द्रकुण्डल प्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेद पद्धते नमः शिवाय ब्रह्मणे प्रणीतवेद पद्धते नमः शिवाय ब्रह्मणे प्रणीतवेद पद्धते नमः शिवाय जिम्हकालदेहदत्त नमः शिवाय जिह्मकालदेहदत्त पद्धते नमः शिवाय जिह् नमः शिवाय ब्रह्म मस्तकाबलिनिबर्धते नमः शिवाय जिंहगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेद पद्धते नमः शिवाय जिह्लदेह दत्तते नमः शिवाय ब्रह्म मस्तकावीनिबद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिंहकालदेहदत्तपद्धते नमः शिवाय ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय जिंहगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीत वेद पद्धते नम शिवाय जिंह काल दत्त पद्धते नम शिवाय कामनाशनाशनाय काशनाय शुद्ध कर्मणे नमः शिवाय शुद्धकर्मणे नमः शिवाय शुद्धकर्मणे नमः शिवाय सामगान साबगाद साबगाद जायमान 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 शर्मणे नमः शिवाय शर्मणे नमः शिवाय शर्मणे नमः शिवाय नाम गानमान साम गान शर्मणे नमः शिवाय शर्मणे नमः शिवाय शर्मणे नमः शिवाय हेमकांति हेम कांति हे कांति चाकचक्या चकचक्या चाकचक्या वर्मणे नम शिवाया वर्मने नम शिवाया नम शिवाया हेम कांति चाकच्य हेमकांति च हेम कांति च वर्मने नम शिवाया वर्मने नम शिवाया वर्मने नम शिवाया श्यामजांग श्यामजासंग साम जुर लब लब्ध लब्ध चर्मणे नम शिवाय चर्मणे नम शिवाय चर्मे नम शिवायजासंग लब्ध सामजासंग लब्ध सामजासंग लब्ध चर्मणे नम शिवाय चर्मणे नमः शिवाय चर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सा मगानजाय शर्मणे नमः शिवाय सा <inizi> शर्मणे नमः शिवाय सा बगादजाय <inizi> शर्मणे नमः शिवाय हेमकान्ति नमः शिवाय हे का चा कच््य वर्मने नम शिवाय हे का चाक्य वर्मने नमः शिवाय लब चर्मण नमः शिवाय साम जासुरांग नमः शिवाय जासुरामलब्धचर्मणे नमः शिवाय नम कामनाशनाय शुद्धकर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय मान शर्मणे नमः शिवाय ता बगादजाय बद शिवाय सा बादजाय बद शिवाय हेमकान्ति नमः शिवाय

लब्धचर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय शर्मणे नमः शिवाय हेमकान्ति चाकचक्यवर्मणे नमः शिवाय सामजासुरङ्गलब्धचर्मणे नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय मानशर्मणे नमः शिवाय हेमकातिचाकचक्यवर्मणे नमः शिवाय सामजा नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय मानशर्मणे नमः शिवाय हेमकान्ति नमः शिवाय शिवाय जन्म मृत्यु जन्म मृत्यु जन्म मृत्यु घोर दुख घोर दुख घोर दुख हारिणे नमः शिवाय हारिणि नमः शिवाय हारिणि नमः शिवाय जन्म मृत्यु जन्म मृत्यु जन्म मृत्यु हारिणे नमः शिवाय हारिणे नमः शिवाय हारिणे नमः शिवाय चिन्मयैक चिन्मययैक चिन्मयैक रूपिमयैक रूप देहधारिणे नमः शिवाय देहधारिणे नमः शिवाय देहधारिणे नमः शिवाय मन्मनोरथा वपूर्ति मन्मनोरथा कारिणे नमः शिवाय कारिणे नमः शिवाय कारिणे नमः शिवाय सन्मनोगताय सन् मनोगताय कामवैरिणे नमः कामवैरिणे नमः कामवैरिणे नमः सन् कामवैरिणे काम वैरिणे नमः शिवाय सन् मनोगताय नमः शिवाय सन् मनोगताय कामवैरिणे नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय जन्म मृत्युघोरदुःख हारिणि नमः शिवाय जन्म मृत्यु भोरदुःख नमः शिवाय चिन्मयैकरूपदेहधारिणि नमः शिवाय चिन्मयैकरूपदेह धारिणि नमः शिवाय चिन्मयैकरूपदेहधारिणि नमः शिवाय शिवायन्मनोरथावपूर्तिकारिणि नमः शिवाय मन्मनोरथावपूर्तिकारिणि नमः शिवाय मन्मनोरथावपूर्तिकारिणि नमः शिवाय सन् कामवैरिणे नमः शिवाय सन् मनोगताय नमः शिवाय सन् मनोगताय नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयै करु धारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणि नमः शिवाय मन्मनोरथावपूर्तिकारिणि नमः शिवाय सन्मनोगताय कामवैरिणि नमः शिवाय जन्ममृत्युघोरदुःखहारिणि नमः शिवाय

i shall be chanting the five shlokas to uh, whatever we learned today then we can do a revision by the participants one round of Lakshmi makara vilambam and the first three stotras of nakshatram hastade namashivaya papaharidivyasindhumastate namashivaya पापदारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेश दिव्यभव्यरूपते नमः शिवाय हे ममे दिनिधरेन्द्र चापते नमः शिवाय नाम मात्र दग्धसर्वपापते नमः शिवाय कामनैकतानहृद्दुरापते नमः शिवाय ब्रह्ममस्तकाबलीनिबद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीत भेद पद्धते नम शिवाय देह दत्त पद्धते नम शिवाय कामनाशनाय शुद्ध कर्मणे नम शर्मणे नम शिवाय हेम चाकचक्यवर्मणे नमः शिवाय समजासुरङ्गलब्धर्मणे नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणे नमः शिवाय

श्रीमदात्मने गुणैक सन् सिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नाम शोषिता नमः शिवाय पामरेत तर... पामर पामरे, पामरे प्रधान बंधवे नमः शिवाय इस नाम mm -hmm. श्री नॉट नाम शो श्रीता जस्ट ए स्मॉल करेक्शन वेल डन सेम श्लोक ओक हराम राम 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 श्री मदात्माने सिंधवे नमः शिवाय कोक बंधवे नम शिवाय नाम शेषिता नमद्भ्भ बांधवे नम शिवाय पामरेतर प्रधान बंधवे नम शिवाय कालभीत विप्रबाल पावते नम शिवाय शूल भिन्न दुष्ट दक्ष पालते नमः शिवाय मूल कारणाय काल कालते नमः शिवाय पालय भुना नमः शिवाय तब धन्यवाद हरि ओम इष्ट इष्ट वस्तु मुख्य दान सेम श्लोक सेकंड श्लोक ओके कालभीतिविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्षपालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालवालते नमः शिवाय तवस्तु मुख्य दान हेतव नम शिवाय दुष्टद्यवशधूमक नम शिवाय सृष्टि रक्षण धर्मसेतवे नम शिवाय अष्टूत वृषेन्द्र केतवेशिवाय आर well, नमस्ते बा नमस्ते इष्ट वस्तु मुख्य दिखेतवे नम शिवाय दुष्ट दैत्य वंश धूमकेतवे नम शिवायक्षा धर्म सेतवे नम शिवाय अष्टमूर्त ये वृक्षेन्द्र केतवे नम शिवाय

योगीश शाश्वत शरण्य भवाब्धि पोत लक्ष्मी नृसिंह मम देहि करावलंबम ब्रह्म नमस्ते मैम ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि संघटितांग्रि कमलामल कांति कांता कांता संघटितांग्र कमलामल कांति कांता लक्ष्मी लसत कुछ सरोहराज हंस लक्ष्मीन्द्र सिंह मम दे करावलंबम अनिता शेट्टीगर नमस्कार मैम संसारदावदहनाकुलभीकरोरु ज्वालावली दग्धतनोरुहस्य त्वत्पादपद्मसरसिं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलं धन्यवाद मेम् स्माल् करेक्षन् When yes. When you pronounce samsara, it is samsara uh, means samsara. Uh, ma, ma, I have to pronounce ma, is it? Yes. You have, you okay. have to pronounce ma, not ma okay. or any other letter. And oh. after bhikaroru, there is no gap. Bhikaroru, jwala If you okay. see hyphen there at the end of the line, that means the next line is chanted together with the first line, the previous line. ओके ओके मैम धन्यवाद मैम जानकी नमस्ते भगिनी संसार जाल पति जगन्निवास सर्वेन्द्रिया बड़ी शाग्र से प्रोत्कित प्रचुरतालुक

दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघातन्निष्पीड्यमान hmm. वपुषः सकलार्तिनाश भवभीति लक्ष्मेंद्र सिंह मम देह करावलमभम संसारप विश दिष्टाग्र गोरी नूर्ते नागारी, दादे, शोरे। नागारी दादे निवास शौरे लक्ष्मी नृसी मम राम राम

संसारवृक्षमगबीजमनन्तकर्म शाकायुतं करणपत्र मनङ्गपुष्पम् आरुह्य दुःखफलिनं पतितो दयालो लक्ष्मी मम देहि करावलम्बम् गौरी रवि संसारवृक्षमघि okay. संसारसागरविशालकरालकालनक्रग्रहग्रसित निग्रह विग्रहस्य व्यग्रस्य रागनिचयोर्निचयोर्मि निपीडितस्य

दीनम विलोकय विभो करुणा निधे माम प्रह्लाद खेद परिहार कृतावतारा लक्ष्मी नृसिंह मम देहि करावलंबम उषा अय्यर धन्यवाद संसार गोर गहने चरतो मुरारे वारोग्रभीक मृग प्रचुरार्दितस्य आर्तस्य मत्सर निधान सु, सुदुक्क सुदुक्कितस्य लक्ष्मी नृसिंह मम देहि करावलंबम ओके okay. कुड रिपीट थर्ड लाइन यस yes. mm -hmm. आर्तस्य मत्सर निधाग नि, निधाग सुदु

बद्वागले यम फटा बहुत जयंता हा कर्षंति यत्र भव पाश शते युतम माम एका किनम पर परवशम चकितम लक्ष्मी दिसिम्ह मम देहि करावलंबम गुड वेरी गुड मीना रामनारायण लक्ष्मीपते कमलनाभ सुरेश विष्णु यज्ञेश यज्ञ मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मीृसिंधम मम देहि करावलंबम कृष्ण कुमारी एकेन चक्रम परिण करें न

अंध्य मेहृत विवेकमारधन से चोरैर्मबलिरीद्रय नाम धेय मोहांधकार कुहरे विपात लक्ष्मी नृ ऋक्लाद नारद पराशर पुंडरीक व्यास आदि भागवत पुंगवः निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नरसिंम्ह मन देही करावलंबं लक्ष्मी नरसिंह चरणाभ्य मदु बिभ्रथेन स्तोत्रं कृतं, स्तोत्रं कृतं शुभकरं भुवि भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पद मखण्ठरूपम् Tomorrow we shall continue learning, uh, we shall revise the eight shlokas from the Nakshatramana Stotram and move ahead and learn the next five shlokas. Few questions here I see. Provide a recording with all stotras. I think in between the classes itself, we've continuously chanted the stotras. We shall definitely let you know if we are uploading any audio with the chanting of just the whole stotra but as of now you can definitely listen to the class recording itself for example today the panelists chanted the whole lakshmi ashtami stotram you can listen to that portion or last time i i think uh, the kalyana Vrishti, i had chanted the whole stotram after the completion you can listen to that until we confirm if we are releasing the whole audio the separate audio and regarding the classes uh, it has been announced as 15 classes so it shall be continuing to the, it shall be moving, ahead. we shall be moving ahead with the classes in the next week also. We shall have classes till next Friday. Uh, Omji, I have a question. Hi. Yes, those Most of questions, kindly of raise your hand. Yeah, because I'm not able to again uh, ask the question, that I don't have this. Uh... Okay. Uh, disabled it's so i don't know for whatever reason but uh in the, sh in the shloka six, six right uh in the shiva panchakshari Nakshatram. see always i get this uh, um, doubt on the you said jih mahe jih, mahe, jih gendra. so always uh that, that's how um and brahma brahma uh this confusion i'm having jih, the second line is jih ma maha jimhagendra Gendra. Yesterday also yeah. we had the same question. When the when there is a combination of an Anus, uh, anunasika and hakara, that's how it is pronounced. Usually oh. Brahma. The Anunasika okay. is pronounced first and the ha is pronounced after that. Okay. So that's and what happens for Jihwa. Okay. When the Hakara Jih comes, that's the case. Jihma Jih it's, No, it's jimhagendra it's, Jimha Gendra. okay. I am good. Okay. So for all other things, it is the first uh, the it's other way around, right? For all um other yes, things I like... am teaching here, that's how we follow okay, standard, okay. and this is the reason for the hakara. Okay, okay when we have the hakara and uh anu, with it, this is the reason. We... Okay, okay, okay. So, thank that's how you, it is so. followed. Yeah, okay. I'm I'm just <laughs> okay, trying to get that. Okay. Thank you.